సువర్ణ రజతస్రజాం చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో మావహ తాం మావహ జాతవేదో లక్ష్మీర్మనవగామినీం యస్యాం హిరణ్యం విధేయం కామశ్వం పురుషానహం ज्वलंती त्रयम् लोके देवजिष्ठामदाराम् ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये अलक्ष्मीर्मे नश्यताम् त्वामणे ओम् आदित्यवर्णे तपसोदजातो वनस्पतिस्तवमुक्षोदमिल्वः तस्य फलार्धपसार्दन्तमायान्तरायाश्च बाह्याः लक्ष्मीः कन्दद्वाराम् द्रादृशाम् नित्यपुष्टाम् करेशिनीम् ईश्वरीम् सर्वभूतानाम् ताभिहोपभये श्रियम् मनसत्काममहाभोगोदिम् राजसत्यवशीमहि पशूनाम् रूपमन्यस्या वै श्रेष्ठेताविदः खर्धमेन घोरेभ्यो दघोरेभ्यो घोरघोरद्रिभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तुर्द्रुवेभ्यः शञ्चमे वयञ्चमे वयञ्चमे।